श्रीमद् वाल्मीकि रामायणं बालकाण्डं द्विसप्ततितमः सर्गः। वसिष्ठ विश्वामित्रौ कुशध्वजसुते भरतशत्रुघ्नार्थं वरयामासतुः जनकस्तदनुमत्य प्राशंस दशरथस्य सुतानां गोदानादिकाः क्रियाञ्चकार। तमुक्तवन्तं वैदेहं विश्वामित्रो महामुनिः उवाच वचनं वीरं वसिष्ठसहितो नृपम् अचिन्त्यान्त्यप्रमेयानि कुलानि नरपुङ्गव इक्ष्वाकूनां विदेहानां नैषां तुल्योऽस्ति कश्चन सदृशो धर्मसम्बन्धः सदृशो रूपसम्पदा रामलक्ष्मणयो राजन् सीता चोर्मिलया सह वक्तव्यं च नरश्रेष्ठ श्रूयतां वचनं मम भ्राताय वीयान् धर्मज्ञ एष राजा कुशध्वजः अस्य धर्मात्मनो राजन् रूपेणाप्रतिमं भुवि सुतद्वयं नरश्रेष्ठ पत्न्यर्थं वरयामहे भरतस्य कुमारस्य शत्रुघ्नस्य च धीमतः वरयेते सुते राजंस्तयोरर्थे महात्मनोः पुत्रा दशरथस्येमे रूपयौवनशालिनः लोकपालसभा सर्वे देवतुल्यपराक्रमाः उभयोरपि राजेन्द्र सम्बन्धेनानुमध्यताम् इक्ष्वाकुकुलमध्यग्रं भवतः पुण्यकर्मणः विश्वामित्रवच श्रुत्वा वसिष्ठस्य मते तदा जनकप्राञ्जलिर्वाक्यम् उवाच मुनिपुङ्गवो कुलं धर्म्यमिदं मन्ये येषां तौ मुनिपुङ्गवौ सदृशं कुलसम्बन्धं यदा ज्ञापयतः स्वयम् एवं भवतु भद्रं वः कुशध्वजसुते इमे पत्न्यौ भजेतां सहितौ शत्रुघ्नभरतावुभौ एकाह्ना राजपुत्रीणां चतसॄणां महामुने पाणीन् गृह्णन्तु चत्वारो राजपुत्रा महाबलाः उत्तरे दिवसे ब्रह्मन् फल्गुनीभ्यां मनीषिणः उत्तरे दिवसे ब्रह्मन् फल्गुनीभ्यां मनीषिणः वैवाहिकं प्रशंसन्ति भगो यत्र प्रजापतिः एवमुक्त्वा वचः सौभ्यं प्रत्युत्ताय कृताञ्जलिः उभौ मुनिवरौ राजा जनको वाक्यमब्रवीत् परो धर्मकृतो मह्यं शिष्योऽस्मि भवतोस्तथा इमान्यासनुमुख्यानि आस्यता मुनिपुङ्गवौ यथा दशरथस्येयं तथा योध्यापुरी मम प्रभुत्वे नास्ति सन्देहो यथार्हं कर्तुमर्हत तथा ब्रुवति वैदेहे जनके रघुनन्दनः राजा दशरथो हृष्टः प्रत्युवाच महीपतिं युवामसङ्केय गुणौ भ्रातरौ मिथिलेश्वरौ ऋषयो राजसङ्घश्च भवद्भ्या बभिपूजिताः स्वस्ति प्राप्नुहि भद्रन्ते गमिष्याम स्वमालयम् श्राद्धकर्माणि विधिवत् विधास्य इति चाब्रवीत् तमापृष्टा नरपतिं राजा दशरथस्तदा मुनीन्द्रौ तौ पुरस्कृत्य जगामाशु महायशाः स गत्वा निलयं राजा श्राद्धं कृत्वा विधानतः प्रभाते काल्यमुत्थाय चक्रे गोदानमुत्तमम् गवां शतसहस्रं च ब्राह्मणेभ्यो नराधिपः एकैकशो ददौ राजा पुत्रानुद्दिश्य धर्मतः सुवर्णशृङ्गः सम्पन्ना स्वत्सा कांस्यदोहनाः गवां शतसहस्राणि चत्वारि पुरुषशभः वित्तमन्यच्च सुबहु द्विजेभ्यो रघुनन्दनः ददौ गोदानमुद्दिश्य पुत्राणां पुत्रवत्सलः ससुतैः कृतगोदानैर्वृतसन् नृपतिस्तदा लोकपालैरिवाभाति
वृतसौभ्य प्रजापति इत्याशे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे द्विसप्ततितमः सर्गः।